याज्ञवल्क्य कृत सूर्य कवचम्। शृणुष्व मुनिशार्दूल सूर्यस्य कवचम् शुभम्। शरीरारोग्यतम् दिव्यम् सर्वसौभाग्यदायकम्। देदीप्यमानमुकुटम् स्फुरन् मकरकुण्डलम्। ध्यात्वा सहस्रकिरणम् स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटम् मे मितद्युतिः। नेत्रम् दिनमनिः पातु श्रवणो वासुरेश्वरः। घ्राणम् कर्म घृणिः पातु वदनम् वेदवाहनः। जिह्वाम् मे मानदः पातु कण्ठम् मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गम् सकलेश्वरः। सूर्यरक्षात्मकम् स्तोत्रम् लिखित्वा पूर्जपत्रके। ददाति यः करे तस्य वशखा सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखम् पुष्टिम् च विन्दति।